भगवन् सर्वधर्मज्ञा सर्वज्ञान विशारदा ब्रह्मांड मोहनम् नाम प्रकृते कवचं वदा। शृणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभम् श्रीकृष्णेनैव कथितम् कृपया ब्रह्मणे पुरा। ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवी तटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा। त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्वा मधुकैटभयोर्भयात्। संजहार रक्तबीजं यद्धृत्वा भद्रकालिका यद्धृत्वा हि महेन्द्रश्च संप्राप कमलालयाम्। यद्धृत्वा च महायोद्धा बाणः शत्रुभयङ्करः यद्धृत्वा शिवतुल्यश्च दुर्वासा ज्ञानिनां वरः। ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः। विचारो नास्ति वेदे च ग्रहणे स्य मनोर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवे नरः। मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठन्तु मन्त्रः पातु सदा मम। ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा। ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा। प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी। जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्स कवचं च सदुर्लभम्। यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवन्वस्त्रालङ्कारचन्दनैः। कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे। यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षजपेनैव सिद्धमेतद्भवेद्ध्रुवम्। लोके च सिद्धकवचो नावसीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे। जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी
यदि स्यात् सिद्ध कवचो विष्णु तुल्यो भवेत् ध्रुवम्। विशारदा ब्रह्मांड मोहनम नाम प्रकृते कवचं वदा। शृणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभम् श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा। ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवी तटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा। त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्वा मधुकैटभयोर्भयात्। संजहार रक्तबीजं यद्धृत्वा भद्रकालिका यद्धृत्वा हि महेन्द्रश्च संप्राप कमलालयां। यद्धृत्वा च महायोद्धा बाणः शत्रुभयंकरः यद्धृत्वा शिवतुल्यश्च दुर्वासा ज्ञानिनां वरः। ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः। विचारो नास्ति वेदे च ग्रहणे मनोर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवे नरः। मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः। ॐ दुर्गे इति कण्ठन्तु मन्त्रः पातु सदा मम। ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरम्। ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा। ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम्। ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा। प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी। जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्स कवचं च सदुर्लभम्। यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवन्वस्त्रालङ्कारचन्दनैः। कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे। यत्फलं
लभते लोकस्तदेतद्धारणे मुने पञ्चलक्ष जपेनैव सिद्धमेतद् भवेत् ध्रुवम् लोके च सिद्धकवचो नावसीदति संकटे न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेत् ध्रुवम् विशारदा ब्रह्मांड मोहनम नाम प्रकृते कवचं वदा श्रुणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभम् श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्वा मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्धृत्वा भद्रकालिका यद्धृत्वा हि महेन्द्रश्च संप्राप कमलालयां यद्धृत्वा च महायोद्धा बाणः शत्रुभयंकरः यद्धृत्वा शिवतुल्यश्च दुर्वासा ज्ञानिनां वरः ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः विचारो नास्ति वेदे च ग्रहणे मनोर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवे नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठन्तु मन्त्रः पातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्स कवचं च सदुर्लभम् यस्मै कस्मै न दातव्यं प्रव
वक्तव्यं न कस्यचित् गुरुमभ्यर्च विधिवन् वस्त्रालङ्कारचन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षजपेनैव सिद्धमेतद्भवेद्ध्रुवम् लोके च सिद्धकवचो नावसीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेद्ध्रुवम् विशारदा ब्रह्माण्डमोहनं नाम प्रकृते कवचं वद शृणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभं श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्वा मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्धृत्वा भद्रकालिका यद्धृत्वा हि महेन्द्रश्च संप्राप कमलालयां यद्धृत्वा च महायोद्धा बाणः शत्रुभयंकरः यद्धृत्वा शिवतुल्यश्च दुर्वासा ज्ञानिनां वरः ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः विचारो नास्ति वेदे च ग्रहणे मनोर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवे नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठन्तु मन्त्रः पातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां मां पातु प्रकृतिः पातु वः
वाहनो च चंडिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी जले स्थले चांतरिक्षे पातु मां जगदंबिका इति ते कथितं वत्स कवचं च सदुर्लभम् यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवन् वस्त्रालङ्कारचन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षजपेनैव सिद्धमेतद्भवेद्ध्रुवम् लोके च सिद्धकवचो नावसीदति संकटे न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेत् ध्रुवम् विशारदा ब्रह्मांड मोहनम नाम प्रकृते कवचं वद श्रुणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभम् श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्वा मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्धृत्वा भद्रकालिका यद्धृत्वा हि महेन्द्रश्च संप्राप कमलालयां यद्धृत्वा च महायोद्धा बाणशत्रुभयंकरः यद्धृत्वा शिवतुल्यस्य दुर्वासा ज्ञानिनां वरः ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः विचारो नास्ति वेदे च ग्रहणे मनोर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवे नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठन्तु मन्त्रः पातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं
ह्रीं श्रीं क्लीमिति पृष्ठञ्च पातु मे सर्वतः सदा। ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम्। ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा। प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका। दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी। जले स्थले चान्तरिक्षे पातु मां जगदम्बिका। इति ते कथितं वत्स कवचं च सदुर्लभम्। यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्च्य विधिवन्वस्त्रालङ्कारचन्दनैः। कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः। स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे। यत्फलं लभते लोकस्तदेतद्धारणे मुने। पञ्चलक्षजपेनैव सिद्धमेतद्भवेद्ध्रुवम्। लोके च सिद्धकवचो नावसीदति सङ्कटे। न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे। जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी। यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेत् ध्रुवम्। विशारदा ब्रह्माण्डमोहनं नाम प्रकृते कवचं वद। शृणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभम्। श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा। ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे। धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा। त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा। ममोच ब्रह्मा यद्धृत्वा मधुकैटभयोर्भयात्। संजहार रक्तबीजं यद्धृत्वा भद्रकालिका। यद्धृत्वा हि महेन्द्रश्च संप्राप कमलालयाम्। यद्धृत्वा च महायोद्धा बाणः शत्रुभयङ्करः। यद्धृत्वा शिवतुल्यश्च दुर्वासा ज्ञानिनां वरः। ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु। मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः। विचारो नास्ति वेदे च ग्रहणे मनोर्मुने। मन्त्रग्रहणमात्रेण
विष्णुतुल्यो भवे नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठन्तु मन्त्रः पातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरम् ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्स कवचं च सदुर्लभम् यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवन् वस्त्रालङ्कारचन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षजपेनैव सिद्धमेतद्भवे ध्रुवम् लोके च सिद्धकवचो नावसीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेत् ध्रुवम् विशारदा ब्रह्माण्डमोहनं नाम प्रकृते कवचं वद शृणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभं श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्वा मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्धृत्वा भद्रकालिका यद्धृत्वा हि महेन्द्रश्च संप्राप कमलालयां यद्धृत्वा च महायोधा बाणः शत्रुभयंकरः यद्धृत्वा शिवतुल्यश्च
दुर्वासा ज्ञानिनां वरः ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरो यञ्च भक्तानां कल्पपादपः विचारो नास्ति वेदे च ग्रहणे स्य मनोर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवे नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठन्तु मन्त्रः पातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्स कवचं च सदुर्लभम् यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवन् वस्त्रालङ्कारचन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षजपेनैव सिद्धमेतद्भवेद्ध्रुवम् लोके च सिद्धकवचो नावसीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेद्ध्रुवम् विशारदा ब्रह्माण्डमोहनं नाम प्रकृते कवचं वद शृणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभं श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्वा
मधुकैट भयोर्भया संजहार रक्तबीजं यत्रुत्वा भद्रकालिका यत्रुत्वा हि महेन्द्रश्च संप्राप कमलालयां यत्रुत्वा च महायोधा बाणः शत्रुभयंकरः यत्रुत्वा शिवतुल्यस्य दुर्वासा ज्ञानिनां वरः ओम दुर्गेति चतुर्थ्यंतः स्वाहांतो मे शिरोवतु मंत्रः षडक्षरोऽयं च भक्तानां कल्पपादपः विचारो नास्ति वेदे च ग्रहणेस्य मनोर्मुने मंत्रग्रहणमात्रेण विष्णुतुल्यो भवे नरः मम वक्त्रं सदा पातु ओम दुर्गायै नमोन्तकः ओम दुर्गे इति कंठन्तु मंत्रः पातु सदा मम ओम ह्रीं श्रीमिति मंत्रोयम् स्कंधं पातु निरंतरं ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति संततम् ऐं श्रीं ह्रीं पातु सर्वांगं स्वप्ने जागरणे सदा प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी जले स्थले चान्तरिक्षे पातु मां जगदंबिका इति ते कथितं वत्स कवचं च सदुर्लभम् यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवन् वस्त्रालंकार चंदनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्ष जपेनैव सिद्धमेतद् भवे ध्रुवम् लोके च सिद्धकवचो नावसीदति संकटे न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेत् ध्रुवम् विशारदा ब्रह्मांड मोहनम नाम प्रकृते कवचं वद श्रुणु वक्षामि हे वत्स कवचं च सुदुर्लभम् श्रीकृष्णेनैव कथितं
कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवी तटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिश्च यत्रुत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यत्रुत्वा मधुकैट भयोर्भयात् संजहार रक्तबीजं यत्रुत्वा भद्रकालिका यत्रुत्वा हि महेन्द्रश्च संप्राप कमलालयां यत्रुत्वा च महायोद्धा बाणः शत्रुभयंकरः यत्रुत्वा शिवतुल्यस्य दुर्वासा ज्ञानिनां वरः ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः विचारो नास्ति वेदे च ग्रहणे स्य मनोर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवे नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठन्तु मन्त्रः पातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्स कवचं च सदुर्लभम् यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवन्वस्त्रालङ्कारचन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षजपेनैव सिद्धमेतद्भवेद्ध्रुवम् लोके च सिद्धकवचो नावसीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेत् ध्रुवम् Thank you.
सर्वं सर्वधर्मज्ञा सर्वज्ञान विशारदा ब्रह्मांड मोहनम नाम प्रकृते कवचं वदा। शृणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभम् श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा। ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवी तटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा। त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्वा मधुकैटभयोर्भयात्। सञ्जहार रक्तबीजं यद्धृत्वा भद्रकालिका यद्धृत्वा हि महेन्द्रश्च संप्राप कमलालयाम्। यद्धृत्वा च महायोद्धा बाणः शत्रुभयङ्करः यद्धृत्वा शिवतुल्यश्च दुर्वासा ज्ञानिनां वरः। ॐ दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरोऽयं च भक्तानां कल्पपादपः। विचारो नास्ति वेदे च ग्रहणेस्य मनोर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवे नरः। मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः। ॐ दुर्गे इति कण्ठन्तु मन्त्रः पातु सदा मम। ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं। ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा। ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम्। ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा। प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी। जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्स कवचं च सदुर्लभम्। यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवन् वस्त्रालङ्कारचन्दनैः। कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे। यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षजपेनैव सिद्धमेतद्भवे ध्रुवम्। लोके च सिद्धकवचो नावसीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे। जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी
यदि स्यात् सिद्ध कवचो विष्णु तुल्यो भवे ध्रुवम्। विशारदा ब्रह्मांड मोहनम नाम प्रकृते कवचं वद। शृणु वक्ष्यामि हे वत्स कवचं च सुदुर्लभम् श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा। ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवी तटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा। त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्वा मधुकैटभयोर्भयात्। संजहार रक्तबीजं यद्धृत्वा भद्रकालिका यद्धृत्वा हि महेन्द्रश्च संप्राप कमलालयां। यद्धृत्वा च महायोद्धा बाणशत्रुभयंकरः यद्धृत्वा शिवतुल्यस्य दुर्वासा ज्ञानिनां वरः। ओम दुर्गेति चतुर्थ्यन्तः स्वाहान्तो मे शिरोवतु मन्त्रः षडक्षरोऽयञ्च भक्तानां कल्पपादपः। विचारो नास्ति वेदे च ग्रहणे मनोर्मुने मंत्रग्रहण मात्रेण विष्णुतुल्यो भवे नरः। मम वक्त्रं सदा पातु ओम दुर्गायै नमोन्तकः। ओम दुर्गे इति कंठन्तु मंत्रः पातु सदा मम। ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं। ह्रीं श्रीं क्लीमिति पृष्ठं च पातु मे सर्वतः सदा। ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम्। ऐं श्रीं ह्रीं पातु सर्वांगं स्वप्ने जागरणे सदा। प्राच्यां मां पातु प्रकृतिः पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी। जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्स कवचं च सदुर्लभम्। यस्मै कस्मै न दातव्यं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवन्वस्त्रालङ्कारचन्दनैः। कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः। स्नाने च सर्वतीर्थानां पृथिव्याश्च प्रदक्षिणे। यत्फलं लभते लोकस्तदे तद्धारणे मुनि
पञ्चलक्ष जपेनैव सिद्धमेतद् भवेत् ध्रुवम्। लोके च सिद्धकवचो नावसीदति संकटे, न तस्य मृत्युर्भवति जले वह्नो विषे ज्वरे। जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी, यदि स्यात् सिद्धकवचो विष्णुतुल्यो भवेत् ध्रुवम्।